वाहृदये हृदयमये अहमृते अमृतं ब्रह्मणे वायुर्मे प्राणे श्रुतः प्राणो हृदये हृदयमये अहमृते अमृतं ब्रह्मणे सूर्यो मे चक्षुषि स्थितः चक्षुरो हृदये हृदयमये अहमृते अमृतं ब्रह्मणे चन्द्रमा मे मनसि श्रुतः मनो हृदये हृदयमये अहमृते अमृतं ब्रह्मणे दिशो मे श्रोत्रे श्रुताः श्रोत्रं हृदये हृदयमये अहमृते अमृतं ब्रह्मणे आपो मे रेतसि श्रुताः रेतो हृदये हृदयमये अहमृते अमृतं ब्रह्मणे पृथिवी मे शरीरे श्रुता शरीरं हृदये हृदयमये अहमृते अमृतं ब्रह्मणे ओषधि वनस्पतयो वेदोमसि श्रुताः लोमानि हृदये हृदयमये अहमृते अमृतं ब्रह्मणे इन्द्रो मे बले श्रुतः बलको हृदये हृदयमये अहमृते अमृतं ब्रह्मणे पर्जन्यो मे मूर्धनि श्रुतः मूर्धा हृदये हृदयमये अहमृते अमृतं ब्रह्मणे ईशानो मे मन्यो श्रुतः मन्यर हृदये हृदयमये अहमृते अमृतं ब्रह्मणे आत्मा आत्मनि श्रुतः आत्मा हृदये हृदयमये अहमृते अमृतं ब्रह्मणे पुनर्मा आत्मा पुनराजुरागात् पुनः प्राणः पुनरागोतवागात् वैश्वानरो रसप्रधानः अन्तस्तिष्ठत्वमृतस्य गोपाः इति यथा लिङ्गमङ्गानि संवृष्य